येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि नित्यम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। युक्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टिपसङ्ख्यानवति शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिर्यङ्काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। गतकक्षायाम् अस्माभिः किं किम् अधीतम्? आद्यन्तपदेकस्मिन् इति सूत्रं तत्र समग्रमधीतम् इति अतिदेशसूत्रम् इति कृत्वा इदानीं पुनः सूत्रकारः संज्ञासूत्रं प्रणयति। किं तत् सूत्रं? तरप्तमपौ घः, तरप्तमपौ घः इति इदं सूत्रम्। अष्टाध्यायीमध्ये प्रथमाध्यायस्य प्रथमपादस्य 22तमं सूत्रम्। अत्र घ इति संज्ञा विधीयते कयोः? तरप्रत्ययान्तस्य तमप्रत्ययान्तस्य इति वा अथवा तरप्रत्ययस्य तमप्रत्ययस्य इति वा? पूर्वम् अस्माभिः एका परिभाषा दृष्टा आसीत्। का सा? संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिः नास्ति इति खलु? संज्ञाविधौ अत्र संज्ञा विधीयते घ इति, तत्र यदि प्रत्ययग्रहणं क्रियते तर्हि तत्र तयोरेव ग्रहणं भवति, न तु प्रत्ययान्तस्य शब्दस्य इति पूर्वम् अस्माभिः श्रुतम्। सा परिभाषा अत्रापि स्मरणीया भवति। तरप् तमप् इति एतौ कौ इति चेत् प्रत्ययौ कुत्र विहितौ? स्मर्यते वा? तरप् इति प्रत्ययः कुत्र विधीयते? तमप् इति प्रत्ययः कुत्र विधीयते? तद्धितप्रकरणे एतौ द्वौ प्रत्ययौ दृश्यते। सूत्रं स्मर्यते वा? सूत्रं न स्मरामि। द्विवचन विभज्योपपदे तरब् ईयस्वनौ इति तरप् प्रत्ययस्य विधानं सूत्रं, विधायकं सूत्रं। तरप् प्रत्ययः अनेन सूत्रेण विधीयते। द्विवचन विभज्य उपपदे तरब् ईयस्वनौ, तरप् प्रत्ययः ईयस्वन् प्रत्ययश्च विधीयते। एवमेव तमप् प्रत्ययः अतिशायने तमभिष्टनौ, तमप् प्रत्ययः इष्टन् प्रत्ययश्च विधीयते अतिशायने। एवं यथा द्वयोर्मध्ये तुलना काचित् क्रियते तत्र तरप्रत्ययः भवति, तत्र अतिशयितः यः भवति तत्र तरप्रत्ययः। बहूनां मध्ये यदा तुलनं भवति, बहूनां निर्धारणं यदा एकस्य भवति तत्र तमप्रत्ययः भवति। उदाहरणं स्मर्यते वा? उदाहरणार्थम् इष्टतमम् उच्यताम् कर्तुरीप्सिततमं कर्म तत्र तमप्रत्ययस्य ग्रहणं क्रियते। को अर्थः तत्र तमप्रत्ययस्य? कर्तुः ईप्सिततमम्। ईप्सितम् इत्युक्ते इष्टतमम् इति। तत्र कारकेषु अत्यन्तम् इष्टतमं कारकम् इत्युक्ते अन्यान्यपि कारकाणि तत्र इष्टान्येव सन्ति। तत्र अत्यन्तम् ईप्सिततमं कारकं यदस्ति, अधिकरणं, करणं, सम्प्रदानम्, अपादानम् इति, येषु सर्वेष्वपि कारकेषु कर्मकारकम् अत्यन्तम् ईप्सिततमं कारकं भवति। अतः बहूनां मध्ये यदा एकस्य निर्धारणं भवति अथवा एकस्य अतिशयितं किमपि भवति तत्र तमप्रत्ययः विधीयते। यदा द्वयोर्मध्ये तुलना भवति तत्र तरप्रत्ययः भवति। तरः
अयं बालः पटुतरः इत्युक्ते रामः पटुः कृष्णः अपि पटुः कृष्णः अनयोः पटुतरः रामः अपि पटुः कृष्णः अपि पटुः अनयोर्मध्ये कृष्णः पटुतरः तत्र पाटवम् अधिकम् अस्ति कृष्णे तत्र तरप्रत्ययः भवति एवं तरप्रत्ययस्य तमप्रत्ययस्य घ इति संज्ञा विधीयते अत्र तरप् इति प्रत्ययः विधीयते प्रत्ययः इत्युक्ते तत्र प्रकृतिः अपि काचित् वर्तते इति अवगम्यते खलु प्रत्ययः विधीयते इति चेत् तत्र काचित् प्रकृतिरपि वर्तते इति अवगम्यते एवं च तरप् इत्युक्ते तरप् विहितं तरप् यस्मात् विधीयते सा प्रकृतिरपि गृह्येत परन्तु अत्र संज्ञासूत्रम् इदं सूत्रं तरप्तमपोघः इति संज्ञासूत्रम् अतः तत्र प्रकृतेः ग्रहणं न भवति केवलस्य प्रत्ययस्य एव ग्रहणं भवति संज्ञाविधौ यदा प्रत्ययग्रहणं भवति तत्र तदन्तविधिः नास्ति तरप् इत्युक्ते तरबन्तं पदम् इति न स्वीकरणीयम् अवगतं वा तरप्तमपो इति कः समासः इति चेत् द्वन्द्वसमासः विग्रहवाक्यं कस्य वदति वा विग्रहवाक्यं किं भवति तरप्च तमप्च इति तरप्तमपो प्रथम द्विवचनम् आम् अस्तु इदानीमेव उक्तं घसंज्ञानिष्ठविधेयतानिरूपित उद्देश्यत्वं किं तरबन्तस्य तमबन्तस्य उत तरप्तमपोः तयोः भवति इदानीं घसंज्ञानिष्ठविधेयतानिरूपित उद्देश्यत्वं किं विधीयते अत्र कस्य विधानमस्ति तरप्तमपो घः घ इत्यस्य विधानं घसंज्ञायाः विधानं अस्य विधानं किमुद्दिश्य विधीयते अथवा कौ उद्दिश्य विधीयते अत्र विधीयते अत्र तरप्तमपोः तरप्तमपौ उद्दिश्य विधीयते एतत् संज्ञानिष्ठ विधेयता निरूपित उद्देश्यत्वं किं कुत्र वर्तते इदानीं उद्देश्यत्वं कुत्र अस्ति इदानीं घ इति शब्दे तरप्तमपौ उद्देश्यः घः इति विधानः विधीयते एवं च घसंज्ञानिष्ठ विधेयतानिरूपित उद्देश्यत्वम् अत्र वर्तते खलु तरप्तमपौ इत्यत्र अत्र किं तरप् अन्तस्य भवति वा तमप् अन्तस्य भवति वा अथवा केवलस्य तरप्तमपौ तरप्तमपोः घसंज्ञा विधीयते वा इति चेत् यथा इदानीं व्याख्यातं केवलं तरप्तमप्रत्यययोः एव भवति न तु तरबन्तस्य तमबन्तस्य कथमिदं संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिः नास्ति अतः केवलयोः तरप्तमपोरेव संज्ञा भवति न तु तदन्तस्य तरबन्तस्य तमबन्तस्य घसंज्ञा न भवति केवलस्य तरप्रत्ययस्य तमप्रत्ययस्य घसंज्ञा भवति अवगतं वा हाँ महोदय इदानीं वृत्तिं पश्यामः तरप्तमप् इति एतौ प्रत्ययौ घसंज्ञौ भवतः अतः सूत्रकारस्य सूत्रं वृत्तिकारः कथं वर्णयति तरप्तमपौ इत्येतौ प्रत्ययौ इति वर्णयति न तु प्रत्ययान्तौ इति अस्य मनसि किं वर्तते वृत्तिकारस्य मनसि संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिर्नास्ति इति परिभाषां स्मरति सः वृत्तिकारः अतः केवलं तमप इति एतौ प्रत्ययौ घसंज्ञौ भवतः इति वदति उदाहरणं किं कुमारी तरा कुमारी तमा एवं ब्राह्मणी तरा
ब्राह्मणी तमा कुमारितरा इति पश्यामः कुमारितरा इत्यत्र किं भवति इयमपि कुमारी सा अपि कुमारी इयमपि कुमारी इयम् अनयोः अतिशयेन कुमारी कुमारी इति कुमारितरा इति भवति तत्र प्रत्ययः किं कुमारी इति प्रातिपदिकं तरप्रत्ययः टाप् द्विवचन विभज्योपपदे तरवीयसनो इति सूत्रेण तत्र तरप् इति प्रत्ययः विधीयते तदनन्तरं किं भवति तरप्रत्ययस्य किम् अवशिष्यते तर इति अवशिष्यते टाप् तस्मिन् समाविशति तरपि समाविशति तरा इति भवति इदानीं कुमारी इति अत्र दीर्घः आसीत् खलु कुमारी इति कुमारी इत्यत्र ईकारः केन सूत्रेण वयसि प्रथमे वयसि प्रथमे इति सूत्रात् तत्र नीप् प्रत्ययः भवति तत्र नीप् इति ईकारः आसीत् कुमारी इति अयं नीप् प्रत्ययः अस्य नीप् प्रत्ययस्य तरप्रत्यये परे ह्रस्वः भवति केन सूत्रेण घ रूपकल्पचैलट् भ्रुवगोत्रमतः तेषु न्यूनेकाचो ह्रस्वः इति सूत्रेण को अर्थः तस्य कुत्र अस्ति इदं सूत्रम् घ रूपकल्पचैलट् भ्रुवगोत्रमतः तृतीये पादे 3:40 घ रूपकल्पचैलट् भ्रुव गोत्र मत हतेषु हतेषु इति सप्तमी विभक्तिः इत्युक्ते एतेषु परतः इति अर्थः न्यः न्यः इति वर्तते न्यः इत्यस्य कोऽर्थः षष्ठी नीप् प्रत्ययः नी इत्यस्य ङेः स्थाने इत्यर्थः अनेकाचः ङः या च ङी कथं स्यात् अनेकाच विशिष्टं स्यात् अत्र ङन्तं पदम् अनेकाच विशिष्टमस्ति वा अथवा अत्र पश्यन्तु कुमारी इत्यत्र योऽयं ङीवन्तं पदम् अस्ति तत् अनेकाच विशिष्टमस्ति वा अस्ति महोदय अस्ति अनेकाचः ङः किं भवति ह्रस्वः भवति कदा भवति घ रूप कल्प चेलट् भ्रुव गोत्र मत हत एतेषु परतः तत्र घ इति घसंज्ञायाः उल्लेखः वर्तते घसंज्ञकेषु परतः किं भवति भाषितपुंस्कात् ङन्तात् भाषितपुंस्कस्य ङेः ङन्तस्य किं भवति ह्रस्वो भवति इति सूत्रेण इदानीं कुमारी तरा इति भवति अवगतं वा एवं च भाषितपुंस्क इति किं महोदय भाषितपुंस्क इत्यस्य को अर्थः इति चेत् इदानीं केचन शब्दाः एवं सन्ति यथा पुल्लिङ्गेपि तदेव पदम् अथवा स एव शब्दः स्त्रीलिङ्गेपि स एव शब्दः व्यत्यासः कुत्र भवति इति चेत् स्त्रीलिङ्गप्रत्यये भवति व्यत्यासः उदाहरणार्थं कुमारी इति का उच्यते कुमारी इति कुमारी इति एका बालिका उच्यते बालिका आम् प्रथमे वयसि या स्थिता वर्तते सा कुमारी इति उच्यते यदि इयं स्त्री कुमारी इति यदि पुमान् अस्ति तर्हि तस्य किम् अभिधेयं स्यात् प्रथमे वयसि कुमारः इति खलु अत्र कुमारः इति पुल्लिङ्गे कुमारी इति स्त्रीलिङ्गे अत्र व्यत्यासः कः स्त्री प्रत्ययः एव डिफरेन्स् बिट्वीन् द टू इस् स्त्री प्रत्ययः एवं खलु भाषितपुंस्कं तदेव नाम स्त्री प्रत्ययस्य पूर्वं तदेव पदं
पुल्लिङ्गे अपि स्यात् पुमांसं भाषति चेत् तर्हि तदेव पदं पुमांसमपि भाषते चेत् तद् भाषितपुंस्कं पदम् इति भवति। क्वचित् तथा न भवति, क्वचित् तथा न भवति। Means if it is earlier a Purlingi pada, then it is called as Bhashita Punska. Is it so? The same pada should also be used in Pullinga. Ajaha, aja, aja, si. क्वचित् शब्देषु एवं न भवति। स्त्रीलिङ्गे अन्यदेव पदं भवति, पुल्लिङ्गे अन्यदेव पदं भवति। एवं च कुमारी इति भाषितपुंस्कं पदं तदिदानीं ह्रस्वतां प्राप्नोति, कुमारितरा इति भवति। अवगतं वा? तरप्रत्ययस्य घसंज्ञायां सति किं भवति? कुमारी इति दीर्घस्य ह्रस्वविधाने अस्य उपयोगः भवति, घरूपकल्पचैलट् इति सूत्रेण। एवं कुमारितमा इत्यत्रापि इयम् आसाम् अतिशयिता कुमारी इति कुमारितमा। कुमारी तमप् टाप् अतिशायने तमभिष्ठनौ इति सूत्रम्। तस्मात् सूत्रात् तमप् इति प्रत्ययः भवति। पूर्ववत् कुमारी इति दीर्घस्य ह्रस्वः विधीयते घरूपकल्पचैलट् इति सूत्रेण, कुमारितमा इति। अवगतं वा? एवमेव ब्राह्मणितरा ब्राह्मणितमा इत्यपि। ब्राह्मणस्य स्त्री ब्राह्मणी इति उच्यते। पुंयोगादाख्यायाम् इति सूत्रम्। ब्राह्मणस्य स्त्री ब्राह्मणी, ब्राह्मणितरा ब्राह्मणितमा एतदुभयं सिद्ध्यति। एवमेव कुमारितरा कुमारितमा इति। तरतमपो इति घसंज्ञा यत्र विधीयते, नाम घसंज्ञा इदानीं विधीयते, तस्य उपयोगः कुत्र कुत्र भवति इति चेत् घप्रदेशाः घरूपकल्पचैलट् भ्रुवगोत्रमतः तेषु न्यून्यकाचो ह्रस्वः इत्यादिषु विधीयते प्रयोगः। अवगतं वा? इदानीम् इदं सूत्रं समाप्य बहुगणवतुडति संख्या इति संख्यासंज्ञाविधायकं सूत्रमिदं। बहुगणवतुडति संख्या इति। अत्र समासः कः अथवा कति पदानि सन्ति अत्र? बहुगणवतुडति संख्या इत्यत्र चत्वारः पदार्थाः सन्ति। द्वौ पदा, द्वे पदे स्तः अत्र। द्वे पदे स्तः। बहुगणवतुडति इति एकं पदं, संख्या इति अपरं पदं। बहुगणवतुडति इत्यत्र कः समासः? समाहारद्वन्द्वः। समाहारद्वन्द्वसमासः। अतः नपुंसकलिङ्गता। बहुगणवतुडतयः इति नास्ति, बहुगणवतुडति इत्येव। इदानीं बहुगणवतुडति संख्या इति संख्यासंज्ञा विधीयते। इदानीं संज्ञाशब्दाः केचन टीघूभ इत्यादयः सन्ति खलु? ते किमर्थम् उपदिष्टाः? ताः संज्ञाः किमर्थम् उपदिष्टाः? लाघवाय खलु? टी इति संज्ञा किमर्थम् उपदिश्यते? घु इति संज्ञा किमर्थम् उपदिश्यते? लाघवार्थम् उपयुज्यते। इदानीं तादृशं किमपि अस्ति वा? इयं संख्या सम् इति संज्ञा चेत् भवति तर्हि तत् लाघवाय इति अवगन्तुं शक्यते। इदानीम् अस्माभिः एका संज्ञा पूर्वं पठिता, प्रगृह्यम् इति। ईदोदे द्विवचनं प्रगृह्यम् इति खलु? तत् लाघवाय प्रयुक्तं वा? लघुता तत्र वर्तते वा? टी घु इत्यादिषु लाघवं दृश्यते, प्रगृह्यम् इत्यत्र तु न दृश्यते। वृद्धिः इत्यत्र न दृश्यते। एवं केचन वृद्धि गुण प्रगृह्यम् इत्येवमादयः प्राचीनाः, ताः संज्ञाः प्राचीनाः संज्ञाः, ते तथैव न क्रियन्ते।
सूत्रकारः किं करोति तथैव अनुकरोति सा ताः संज्ञाः तथैव अनुक्रियते सूत्रकारेण अत्रापि संख्या इति या वर्तते सा अनुक्रियते अन्यापि वर्तते एकवचनं कारक सर्वनाम एताः संज्ञाः सन्ति येषाम् अर्थः अपि अपेक्षितः वर्तते अन्वर्थकाः एताः सर्वनाम इति कस्य अस्ति संज्ञा सर्वनाम इति संज्ञा कस्य सर्वादीनि सर्वनामानि सर्वादीनि सर्वनामानि तत्र सर्वेषां नाम इति सर्वनाम इति वर्तते तस्य अर्थः इदानीं तत्र त्वम् इति पदं वर्तते वा तत्र युष्मदस्मत् भवतु किं युष्मत् पदं वर्तते तत्र सर्वनाम खलु सर्वनाम गणे सर्वादिगणे क्षम्यतां सर्वादिगणे युष्मत् इति पदं वर्तते युष्मत् इति पदं कस्य वाचकं सर्वेषां वाचकं सर्वेषां वाचकं तत् त्वम् इति सर्वान् सम्बोधयितुं शक्यते खलु त्रिषु लिङ्गेषु एवं त्रिषु लिङ्गेषु सर्वानपि प्रथमपुरुष मध्यम तत्र कस्यचित् व्यक्तिविशेषः नापेक्ष्यते तत्र लिङ्गविशेषः नापेक्ष्यते तत्र एवं सर्वेषां वाचकम् अतः सर्वनाम इति करोति इति कारकम् एकस्य अर्थस्य वाचकः इति एकवचनम् एवं च एकवचनं कारकं सर्वनाम इत्यादि संज्ञाः इत्यादयः याः संज्ञाः सन्ति ताः संज्ञाः अन्वर्थकाः सन्ति ते तथैव उपदिश्यन्ते अत्रापि संख्या इति पदं वर्तते संख्या इत्यस्य अस्मिन् सूत्रेपि संख्या इति संज्ञापदम् अन्वर्थकम् उपदिश्यते संख्यायते अनया इति संख्यायते अनया इति संख्या एवं च सम्यक् आख्यानम् इत्यर्थः गणना इत्यपि अर्थः तत्र वर्तते सम्यक् गणना यया क्रियते सा संख्या तेन किं भवति 1 2 3 1 2 3 4 5 6 इति संख्यावाचकाः पदानि यानि सन्ति संख्यावाचकानि पदानि यानि सन्ति तेषामपि संख्यासंज्ञा भवति अन्वर्थकत्वात् पश्यामः एतत् सर्वम् अत्र वृत्तिं पश्यन्तु का वृत्तिः बहुगणवतुडति इति एते संख्यासंज्ञा भवन्ति बहुगणवतुडति इदानीं बहु इति शब्दः अयं बहु इति प्रातिपदिकं गण इति शब्दः वतु इति प्रत्ययः एवं डति इत्यपि प्रत्ययः बहुगण इति एतौ शब्दौ वतुडति तावत् प्रत्ययौ बहुगणवतुडति इति एते संख्यासंज्ञा भवन्ति बहुशब्दस्य उदाहरणं पश्यन्तु बहुशब्दस्य उदाहरणं किं भवति बहुकृत्वः बहुधा बहुकः बहुशः इति बहुशब्दस्य संख्यासंज्ञायां किं प्रयोजनम् इति चेत् एते प्रत्ययाः भवन्ति बहुशब्दस्य संख्यात्वे बहुशब्दस्य कः अर्थः अभिप्रेतः बहु बहु इति शब्दस्य बहुरोदनः बहुवचनं नाम 1 2 3 4 5 एवं बहु एवमेव वैपुल्यं विपुलता इति अर्थः विवक्षितः विपुलता इति अर्थः तदा उदाहरणार्थम् अत्र किं दत्तम् उदाहरणं बहुरोदनः अयं बालः बहुरोदनः वर्तते को अर्थः अस्य रुदति इति रोदनः बहुत रोता है
तो एवं बहुरोदनः अयं बालः अथवा अयं शिशुः बहुरोदनः। अत्र बहु इत्यस्य कः अर्थः विपरीतः? हाँ, वैपुल्यम् इति, विपुलता इत्यर्थः। वैपुल्यम्। अत्र 1 2 3 4 सः अर्थः अत्र नाभिप्रेतः। द्विवारात् ऊर्ध्वं रोदति इत्यस्मिन् अर्थे बहुरोदनः इति नोच्यते। बहुवारं रोदति, तस्य गणना कर्तुं न शक्यते। बहुरोदनः इति तत्र विपुलार्थः अस्य वर्तते। संख्या इति पदम् अन्वर्थकम् इत्युक्तं। संख्यायते अनया इति संख्या इत्युक्तम्। अतः बहुशब्दः यदा विपुलम् अर्थं वक्ति तदा बहुशब्दस्य संख्यासंज्ञा नास्ति। कुतः? तत्र संख्यायते अनया इत्यर्थस्य तत्र अवकाशः नास्ति खलु। बहुरोदनः इत्यत्र कतिवारं रोदति इति वक्तुं न शक्यते। बहुरोदन इत्यस्य को अर्थः? बहु रोदति, रोदिति, क्षम्यतां, बहु रोदिति इति तत्र 1 2 3 इति गणना कर्तुं न शक्यते इति कारणेन बहुशब्दः यदा एवं गणने भवति तदा संख्यासंज्ञां लभते। अन्येषु अर्थेषु न भवति संख्या इति संज्ञा। बहुकृत्वः, बहुधा, बहुकः, बहुशः। एवं गणशब्दस्यापि गणकृत्वः, गणधा, गणकः, गणशः। गणशब्दस्य अर्थः वर्तते कः? अयं समूहः, संघः इति। संघः इत्यपि अर्थः वर्तते। एवं संघे अर्थे यः गणशब्दः वर्तते तस्य संख्यासंज्ञा नास्ति। कुतः? तत्र समूहार्थः विवक्षितः, न तु गणना। गणशब्दस्य कः अर्थः विपरीतः इति चेत् गणना इत्यस्मिन् अर्थे गणशब्दः वर्तते। गणनां करोति, गणनां करोति इत्यस्य को अर्थः? कौण्टिङ्ग् करोति इत्यर्थः खलु। कौण्टिङ्ग् करोति। हाँ, तो एवं तस्मिन् अर्थे गणना इत्यस्मिन् अर्थे यः गणशब्दः वर्तते तस्य अत्र ग्रहणं भवति। कुतः? संख्या इत्यस्य अन्वर्थसंज्ञा अस्ति इति कारणेन। गणशब्दः तावत् समूहे अपि वर्तते। यथा उदाहरणार्थं भिक्षूणां महान् गणः, भिक्षूणां महान् गणः आगतः। मेलां द्रष्टुं भिक्षूणां महान् गणः आगतः। तत्र गणशब्दस्य कः अर्थः? समूहः इत्यर्थः। भिक्षूणां महान् समूहः आगतः इति अर्थः तत्र अभिप्रेतः वर्तते। तस्य संख्यासंज्ञा न भवति। गणः, गणशब्दस्य यदा गणना इत्यर्थः तत्र एव संख्यासंज्ञा भवति। तत्र गणकृत्वः, गणधा, गणकः, गणशः इति उदाहरणानि। एवं वतुप्रत्ययः, संख्याया परिमाणे वतु इति सूत्रम्। इत्तदेतेभ्यः, क्षम्यताम्, इत्तदेतेभ्यः परिमाणे वतु इति सूत्रम्। इत्तदेतेभ्यः परिमाणे वतु इति सूत्रम्। तस्मात् सूत्रात् यः वतुप्रत्ययः विधीयते तस्य किं भवति? संख्या इति संज्ञा भवति। तत्परिमाणम् अस्य इति तावत्, एतावत्। श्रुतं वा पूर्वम् इदं पदं? तावत् करोति, एतावत् करोति इत्यस्य को अर्थः? तत्प्रमाणं करोति इत्यर्थः। एतावत् प्रमाणं करोति इत्यर्थः। तावत् करोति, एतावत् करोति। एवं तावत् इति शब्दस्य किं भवति? संख्यासंज्ञा भवति। अथवा वत् इति प्रत्ययस्य, क्षम्यतां, वत् इति प्रत्ययस्य किं भवति? संख्यासंज्ञा भवति। संज्ञायां सति कृत्वसुच् इत्यादयः प्रत्ययाः भवन्ति संख्यासंज्ञायां सति। तावत् कृत्वः, तावत् धा, तावत् कः, तावत् छः इति। एवं डति प्रत्ययः।
किमस्सङ्ख्यापरिमाणे डति च इति सूत्रम्। अस्मात् सूत्रात् डति प्रत्ययः भवति, कति इति शब्दः भवति। कति इति डति प्रत्ययान्तं पदम्। कति शब्दस्य इदानीं संख्यासंज्ञा, संख्यासंज्ञायां सति कतिकृत्वः, कतिधा, कतिकः, कतिशः इति एवं भवति। बहुकृत्वः इति एकवारं पश्यामः। बहुशब्दात् कृत्वसुच् इति प्रत्ययः भवति। संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच् इति सूत्रस्य इति इदं सूत्रं। संख्यायाः संख्यावाचकात् पदात् क्रियायाः अभ्यावृत्तिगणनम् इति यदि अर्थः विवक्षितः तदा कृत्वसुच् इति प्रत्ययः भवति। अभ्यावृत्तिगणनं नाम आवृत्तिगणनं, पुनः पुनः गणनं, पुनः पुनः यदि सा एव क्रिया पुनरावर्तते चेत् तस्याः आवृत्तेः गणनं यदा क्रियते। यदि एकवारं सम्पन्नं पाकं करोति अम्बा, एकवारं पचति, द्विवारं पचति, त्रिवारं पचति, लैफ् लाङ्ग् पचति। तत्र बहुकृत्वः इति वक्तुं शक्यते। वैपुल्यार्थे तदा बहुशब्दः तदा न भवति। एकस्मिन्नेव दिने यदि द्विधिकं पचति तर्हि बहुकृत्वः इति वक्तुं शक्यते। अम्बा बहुकृत्वः पचति इति वक्तुं शक्यते। क्रियायाः अभ्यावृत्तिगणना यदा भवति, अभ्यावृत्तिः इत्युक्ते आवृत्तेः गणनं। क्रिया यदा पुनः पुनः आवर्तते तस्याः यदा गणनं भवति तदा कृत्वसुच् इति प्रत्ययः भवति। बहुशब्दः संख्यावाचकः इदानीं संख्यासंज्ञां लभते बहुगणवतुडति संख्या इति सूत्रात्। अतः संख्यावाचकात् अथवा संख्यासंज्ञकात् बहु इति शब्दात् कृत्वसुच् इति प्रत्ययः भवति क्रियाभ्यावृत्तिगणने इत्यस्मिन् अर्थे। कृत्वसुच् इति प्रत्यये किम् अवशिष्यते इति चेत् कृत्वस् इति अवशिष्यते। उकारः लुप्यते, चकारोऽपि लुप्यते। तदनन्तरं बहुकृत्वस् सु इति अस्ति, एवं वा? सु कथमागतं? बहुकृत्वस् इत्यस्य तद्धितान्तत्वात्, तद्धितान्तत्वात् कृत्तद्धितसमासाश्च इति प्रातिपदिकत्वात् सुप्। कृत्तद्धजेति प्रातिपदिकात् सुप्। तदनन्तरं किं भवति? हलन्यादि लोपः। हलन्तं पदं वर्तते, तस्मात् परस्य सु इत्यस्य लुक् भवति। सकारस्य कृत्वस् इति सकारस्य ऋत्वविसर्गौ भवतः किं भवति? बहुकृत्वः इति भवति। भवति लम्बा प्रत्यय कृत्वसुच्। यदि कश्चित् अवैयाकरणः स्यात् तर्हि सः किं वा मन्यात्? क्त्वा प्रत्ययः कश्चित् कृ धातोर्भवति इति मन्यते। कृत्वा बहुवारं करोति इति कृत्वा कृत्वा इति पदम् उपयुज्यते खलु, इति कृत्वा इति ऐसा करके एवं अवैयाकरणः कश्चित् एवं भ्राम्येत। बहुकृत्वः इति कृत्वसुच् इति प्रत्ययः भवति। एवं बहुधा, बहुधा इत्यत्र किं भवति? बहुशब्दात् धा इति प्रत्ययः। धा प्रत्ययस्य विधायकं सूत्रं किं स्मर्यते वा? संख्याया विधार्थे धा इति सूत्रम्। संख्यावाचकात् शब्दात् किं भवति? प्रातिपदिकात् विधा इत्यस्मिन् अर्थे धा इति प्रत्ययः भवति। विधा इत्यस्य को अर्थः? प्रकारः इत्यर्थः। धा प्रत्ययस्य प्रकारः इत्यर्थः। बहुधा इत्यस्य को अर्थः? बहुप्रकारं करोति इत्यर्थः। बहुप्रकारः इत्यर्थः। बहु इति धा। कृत्तद्धजेति प्रातिपदिकात् सुप्। बहुशब्दात् धा प्रत्ययः संख्याया विधार्थे धा इति। तदन्तस्य तद्धितान्तत्वात् प्रातिपदिकसंज्ञा। अस्य तद्धितश्च सर्वविभक्तिः इति सूत्रात् अव्ययसंज्ञा भवति।
बहुधा इत्यस्य तद्धितश्च असर्व विभक्तिः इति सूत्रात् अव्ययसंज्ञा भवति। अव्ययादाप्सुपः इति तस्य सुपः लुक् भवति। बहुधा इति भवति तस्य सुपः लुक् भवति। लुकि जाते बहुधा इति तथैव अवशिष्यते। अवगतं वा? तो एवं च बहुधा एवं बहुकः बहुशब्दात् क इति प्रत्ययः कन् प्रत्ययः क्षम्यतां कन् प्रत्ययः केन सूत्रेण बहुशब्दात् कन् प्रत्ययः संख्यायाः अतिशदन्तायाः कन् संख्यावाचकादिशब्दात् अतिशदन्तायाः कन् प्रत्ययो भवति। ति शब्दान्तः न स्यात्। उदाहरणार्थं 20 90 70 इति शब्दः न स्यात् अन्ते। एवं शत् इति अन्ते न स्यात्। 50 30 39 इति शत् इति अन्तः न स्यात्। अतिशदन्तायाः संख्यायाः कः प्रत्ययो भवति? कन् इति प्रत्ययः भवति। बहुशब्दात् इदानीं बहुशब्दः ति अन्तः अस्ति वा? शतन्तः अपि नास्ति ति अन्तः अपि नास्ति। संख्यासंज्ञा अस्ति वा अस्य? अस्ति बहुगणवतुडति संख्या इति। बहुगणवतुडति संख्या इति सूत्रात् कन् संख्यासंज्ञा अस्ति। अतः संख्यावाचकात् शब्दात् किं भवति? कन् प्रत्ययः भवति। बहु कन् प्रत्ययस्य किम् अवशिष्यते? क तदन्तात् तद्धितान्तत्वात् प्रातिपदिकत्वात् सुबुत्पत्तिः बहुकः इति रूपम्। स्क्रीन् मध्ये किमपि न दृश्यते महोदय। एवं वा? दृश्यते वा? मह्यं किमर्थं न दृश्यते? बहुकः इति एवं सिद्ध्यति। एवं बहुशः इति बहुकः का अर्थ क्या? बहुकः इत्यस्य अर्थः वा? एवम् एकं निमिषम्। तत्र प्राग्दैवति आर्हीयेषु अर्थेषु आर्हादगोपचसंख्यापरिमाणार्थक् इति तत्र तत् पश्यन्तु। अष्टाध्यायी वर्तते वा? कृपया पश्यन्तु। इदं सूत्रं कुत्र अस्ति? पञ्चमाध्यायस्य प्रथमे पादे वर्तते इदं सूत्रं। संख्यायाः अतिशदन्तायाः कन् इति। प्रायेण 30तमात् सूत्रात् प्रागेव स्यात्। 30 20तः 30 पर्यन्तम् अस्मिन् मध्ये संख्याया अतिशदन्तायाः कन् इति लब्धं वा? लब्धं वा? अष्टाध्यायी अस्ति वा? तत्र किं किम् अनुवर्तते तत्र पश्यन्तु। प्राग्वते आर्हादगोपुच्छ संख्या परिमाणाठक् इति सूत्रं स्यात् तत्र अस्ति वा? आर्हादगोपुच्छ संख्या परिमाणाठक् इति सूत्रं। तस्य आर्हीय प्रत्ययाः इति वर्तते। तत्र अस्मिन्नेव पादे तदर्हति इति सूत्रं वर्तते। पश्यन्तु कृपया। तदर्हति इति अस्ति वा अग्रे? तदर्हति छेदादिभ्यो नित्यं 63 महोदय। 63 सर। एतत् सूत्रपर्यन्तं येषु अर्थेषु प्रत्ययाः विधीयन्ते
येषु अर्थेषु प्रत्ययाः विधीयन्ते तेषु यदि संख्यावाचकः शब्दः कश्चित् भवति तर्हि किं भवति? यदि संख्यावाचकशब्दः ति अन्तः न स्यात् शदन्तश्च न स्यात् तदा कन् इति प्रत्ययः भवति। अत्र अर्थः कः विवक्षितः? उदाहरणार्थं तेन क्रीतं, तेन क्रीतम् इति सूत्रं वर्तते 36 वर्तते वा? तेन क्रीतम् इति सूत्रं वर्तते। इदम् आर्हात् आर्हीय प्रत्ययेषु भवति वा? तदर्हति इत्यस्य सूत्रस्य प्राग् वर्तते खलु? इत्यस्मात् सूत्रात् प्राग् वर्तते। आर्हाद गोपच्छ संख्या परिमाणाठक् इति सूत्रम् 19तमं सूत्रम् अस्ति वा? ततः आरभ्य तदर्हति इति एतत् सूत्रपर्यन्तं संख्यावाचकात् शब्दात् मध्ये पठितेषु अर्थेषु कन् प्रत्ययः भवति इति अर्थः। अत्र तेन क्रीतम् इति एकं सूत्रं, तस्य ईश्वरः इति एकं सूत्रम्, एवमेव तस्य वापः इति एवं सूत्रम्, एवं तत्र विदिते इति च इति एवं येषु अर्थेषु संख्यावाचकात् शब्दात् किं भवति? कन् प्रत्ययो भवति। यदि ति अन्तः न स्यात् शत् अन्तः न स्यात्। उदाहरणार्थं बहुभिः क्रीतं, बहुभिः धनैः क्रीतम् इदं पुस्तकम्। तत्र बहुकं पुस्तकम् इति उच्यते। एवं तेन क्रीतम् अथवा तस्येश्वरः, बहूनाम् ईश्वरः इति बहुकः। एवं वक्तुं शक्यते। तो बहुकः इति एवं सिद्ध्यति। कन् प्रत्ययः आर्हीयेषु अर्थेषु इति उच्यते। आर्हीयः अर्थः अत्र आर्हादगोपच्छ संख्यापरिमाणाठक् इति आरभ्य तदर्हति इति एतत् सूत्रं पर्यन्तं येषु अर्थेषु विहिताः प्रत्ययः तेषु संख्यावाचकात् कन् प्रत्ययः विधीयते। अर्थः कश्चित् वर्तते अत्र, तस्येश्वरः, तेन क्रीतम् इत्यादि। अस्मिन् अर्थे संख्यावाचकात् कन् प्रत्ययः भवति। भवतु वा? एवम्। इदानीं बहुशः इति, बहुशः इत्यत्र कः प्रत्ययः? शस् इति प्रत्ययः। बहुशब्दात् शस् प्रत्ययः। कस्मात् सूत्रात्? संख्यैकवचनाच्च वीप्सायां, संख्यैकवचनाच्च वीप्सायां। वीप्सायां द्योतमानायां किं भवति? संख्यावाचकात् एकवचनाच्च किं भवति? शस् इति प्रत्ययः भवति। एकैकशः को अर्थः अत्र? एकैकशो ददाति, बहुशः ददाति। को अर्थः बहुशः ददाति इत्यस्य? फलं बहुशः ददाति, बहुभ्यः बहुभ्यः ददाति इत्यर्थः। वीप्सा, वीप्सा, वीप्सा इत्यस्य को अर्थः? पुनः पुनः पुण्यं वीप्सा, पुनः पुनः करणं। तत्र संख्यावाचकात् शब्दात् किं भवति? एकवचनात् च वीप्सायां द्योतमानायां किं भवति? शस् इति प्रत्ययः भवति। बहुशब्दात् तत्र किं भवति? शस् इति प्रत्ययः। अत्र शस् प्रत्ययस्य सकारस्य इत्संज्ञा नास्ति। कुतः? प्रयोजनाभावात्। शस् इति प्रत्ययः विधीयते, तस्य शस् प्रत्ययस्य सकारस्य इत्संज्ञा प्राप्नोति। केन सूत्रेण? हलन्त्यं, हलन्त्यं, हलन्त्यम् इति सूत्रेण इत्संज्ञा प्राप्नोति। विभक्तिसंज्ञा अस्य नास्ति। शस् प्रत्ययस्य विभक्तिः इति संज्ञा नास्ति।
तथापि सित् प्रत्ययस्य इत्संज्ञायां सति किमपि प्रयोजनं नास्ति। अत्र प्रयोजनं नास्ति, बहुत्र स्यात् परन्तु अत्र नास्ति। महोदय शस् प्रत्ययस्य विभक्तिसंज्ञा कथं? नास्ति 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 इति वाक्यमपि न भवेत् किल, प्रत्ययः सः, तत्तु प्रत्ययं किल। सत्यं सत्यं, न विभक्तौ तु स्माः इति सूत्रेण तस्य संज्ञा निषेधः इति कश्चित् भवेत्। न विभक्तौ तु स्माः इति निषेधः अत्र न प्रवर्तते, यतः शस् प्रत्ययस्य विभक्तिसंज्ञा नास्ति। अतः न विभक्तौ तु स्माः इति सूत्रं न प्रवर्तते। तर्हि सकारस्य इत्संज्ञा कथं वार्यते, इत्संज्ञा कथं न स्यात् अत्र इति चेत् प्रयोजनाभावात् न स्यात्। यथा अय अव आय आव इत्यादिषु यकारवकारयोः इत्संज्ञा न भवति यथा प्रयोजनाभावात्, एवम् अत्रापि शस् प्रत्ययस्य सकारस्य इत्संज्ञा न भवति प्रयोजनाभावात्। अवगतं वा? सुपवर्तिंग वही विभक्ति संज्ञा, सुपवर्तिंग कोई विभक्ति संज्ञा होता है ना? विभक्तिश्च एवं ये शस् तो तद्धित प्रत्यय है, सो सुप में नहीं आता है और तिंग में नहीं आता है, सो इसीलिए एकं तत्र एकं प्रकरणं वर्तते यत्र विभक्तिसंज्ञा विधीयते। कुत्र इति चेत् तत्र पश्यन्तु, पञ्चमाध्यायस्य तृतीयपादम् एकवारं पश्यन्तु। अस्ति वा अष्टाध्यायीपुस्तकं? तत्र पश्यन्तु कृपया। तत्र आदिमं सूत्रं किं? प्राग्दिशो विभक्तिः इति सूत्रम्। तत्र दिक्शब्देभ्यः सप्तमी पंचमी इति एकं सूत्रं स्यात्। दिक्शब्देभ्यः सप्तमी पंचमी प्रथमाभ्यो दिग्देशकालेष्वस्तातिः इति एकं सूत्रं स्यात्। अस्ति वा तत्र? प्रायेण 30 तस्मात् प्रागेव स्यात्, 30 सूत्रात् प्राक्। 25, 20, 30 मध्ये 27 दिक्शब्देभ्यः सप्तमी पंचमी। दिक्शब्देभ्यः इति तत्र दिक् इति पदं वर्तते वा? दिक् प्राक् दिशः विभक्तिः। दिक्शब्देभ्यः प्राक् किं भवति? एतेषां प्रत्ययानां विभक्तिः इति संज्ञा भवति तद्धितेषु। उदाहरणार्थं तत्र वर्तते इदं सूत्रम्, इदमोहः इति सूत्रम्। इदमोहः इति सूत्रम् दृष्टं वा? तत्र सप्तम्यास्त्रल् इदमोहः इति सूत्रम्। अथवा तदपि मास्तु, अन्यद् वदामि। भवतु मास्तु। इदानीम् इदं शब्दात् सप्तमी विभक्तिर्भवति इति मन्ये। इदं शब्दात् सप्तमी विभक्तौ सति किं भवति रूपम् इदं शब्दस्य? अस्मिन् इति रूपम्, अस्मिन् इति पुल्लिङ्गे। तत्र किं भवति? इदं शब्दात् सप्तमी विभक्तिः, तस्मात् किं भवति? ह इति प्रत्ययो भवति। सप्तम्याः त्रल्, तस्य अनन्तरं सूत्रम् इदमः हः। इदं शब्दात् उत्तरस्य इदं शब्दात् सप्तमी समर्थात् प्रातिपदिकात् ह इति प्रत्ययो भवति त्रल् प्रत्ययं बाधित्वा। तेन किं भवति रूपम्? इह इति रूपम्। इह इति शब्दम्, इह इति शब्दः अनेन अस्मात् सूत्रात् सम्पद्यते। इह इति रूपम्। इह इति शब्दस्य इदानीं ह इति प्रत्ययस्य विभक्तिः इति संज्ञा वर्तते। प्राग्दिशो विभक्तिः, अस्य प्रत्ययसंज्ञापि वर्तते, तद्धितसंज्ञापि वर्तते, विभक्तिसंज्ञापि वर्तते। अवगतं वा?
नाम तद्धितप्रत्ययानां मध्ये विभक्तिसंज्ञकाः केचन प्रत्ययाः सन्ति। अतः अत्र भ्रान्तिः न स्यात्, शस् प्रत्ययः अपि तद्धितसंज्ञकः कश्चित् इति। अत्र तद्धितेष्वपि केचन प्रत्ययानां केषाञ्चन प्रत्ययानां तावत् विभक्तिसंज्ञा वर्तते, परन्तु शस् प्रत्ययः तेषु नास्ति। विभक्तिसंज्ञा स्यात्, तेन हलन्त्यम् इति निषेधः स्यात् इति न मन्तव्यम्। अत्र प्रयोजनाभावात् सकारस्य इत्संज्ञा नास्ति। अस्तु, तद्धिते कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञा, तद्धितान्तं पदम् इति कृत्वा तदस्य प्रातिपदिकत्वात् सुप, तस्य पुनः तद्धितश्च असर्वविभक्तिः इति अव्ययसंज्ञा भवति। अव्ययादाप्सुपः इति लुग् भवति। बहुशस्, बहुशस् तस्य सकारस्य ऋत्वविसर्गो भवतः, तर्हि बहुशः इति रूपम्। शसस्सकारस्य ऋत्वं विसर्गं च विसर्गता च बहुशः इति रूपम्। अवगतं वा? बहुशः करोति, बहुशः ददाति, बहुशः पठति। को अर्थः? पुनः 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 बहुवारं पठति इत्यर्थः। बहुवारं करोति इत्यर्थः। एवं गणकृत्वः, गणधा, गणकः, गणशः, गणाशः इति स्यात्, गणशः इति भवति। एवं गणकृत्वः इत्यत्र कृत्वसुच् प्रत्ययः, संख्यायाः क्रियाभ्यावर्त्यगणने कृत्वसुच् इत्यस्मिन् सूत्रे इत्यस्मात् सूत्रात् कृत्वसुच् प्रत्ययः गणकृत्वः इति पदम्। धा इति प्रत्ययः कस्मात् सूत्रात्? संख्याया विधार्थे धा। अत्रापि दीर्घः मुद्रणदोषः, टङ्कणदोषः, गणधा इति। एवं गणकः संख्यायाः अतिशदन्तायाः कन्, गणकः। गणशः अत्र संख्यैकवचनाच्च वीप्सायाम् इति शस्, गणशः। अवगतं वा? इदानीं तावत् इति पदं, तावत् इति पदं कथं सिद्ध्यति? तत्प्रमाणम् अस्य इति तावत्, तत्प्रमाणम् अस्य इति तावत्। सूत्रं किं? यत्तदेतेभ्यः परिमाणे वतु इति सूत्रम्। यत् तत् एतेभ्यः किं भवति? परिमाणे अर्थे वतुप् इति प्रत्ययः भवति। तत् प्लस् वतुप् खलु? एवम् अग्रे किं भवति? तकारस्य आकारादेशो भवति। आ सर्वनाम्नः इति सूत्रम्। कुत्र अस्ति इदं सूत्रम्? आ सर्वनाम्नः 6.3 षष्ठाध्यायस्य तृतीये पादे वर्तते इदं सूत्रम्। एकनवतितमम्। तत्र किमपि अनुवर्तते, वतुषु इति। अस्य सूत्रस्य पूर्वतनं सूत्रम्। किं तत् सूत्रम्? दृक् दृश वतुषु। दृक् दृश् एवं दृश, अन्यत् वतु। वतु इत्यस्य अस्यैव ग्रहणं, वतु प्रत्ययस्य ग्रहणम्। अस्मिन् वतु प्रत्यये परे सर्वनाम्नः किं भवति? आकारादेशो भवति। आ सर्वनाम्नः, सर्वनाम्नः इति षष्ठी विभक्तिः। सर्वनाम्नः स्थाने आ इति आदेशो भवति। कदा? दृक् दृश वतुषु। उदाहरणार्थं तद्रूपम् अस्य तादृक् भवति वा? एवं तादृशः, एतादृशः, तादृशः। ता इति आकारः श्रूयते वा तत्र? कस्मात् सूत्रात् इति चेत् अस्मादेव, आ सर्वनाम्नः इति सूत्रम्। एवं तावत्, तत् प्रमाणम् अस्य इति तावत्, तत्र आकारादेशः अनेन सूत्रेण विधीयते, आ सर्वनाम्नः इति सूत्रेण। एवं च तावत् इति रूपं भवति। भवतु वा? तावत्
कृत्वः तावत् कृत्वः तावत् प्लस कृत्वसुच् प्रत्ययः तावत् कृत्वः इत्यादि तावत् कृत्वः तावद्धा तावच्छः एतत् सर्वं तथैव भवति अवगतं वा एवं कति डति प्रत्ययान्तस्य उदाहरणं कति कति शब्दः कथं भवति किमः संख्यापरिमाणे डति च इति डति प्रत्ययः किमः संख्यापरिमाणे संख्यायाः परिमाणे अर्थे किं भवति किं शब्दात् डति प्रत्ययः भवति नाम किं शब्दस्य कः अर्थः प्रश्नः अर्थः खलु किं शब्दस्य प्रश्नः अर्थः यदि अयं प्रश्नः संख्याविषयकश्चेत् संख्यापरिमाणं चेत् भवति तदा डति प्रत्ययो भवति कति शब्दस्य इदानीं कः अर्थः भवति हाउ मेनी टाइम्स इति खलु हाउ मेनी कतिवारम् इति कतिवारम् इत्येव संख्यायाः यदा परिमाणं भवति सः प्रश्नः यदि संख्याविषयकश्चेत् भवति तर्हि तत्र डति प्रत्ययो भवति संख्यायाः परिमाणे संख्यापरिमाणे अर्थे किं शब्दात् डति इति प्रत्ययः भवति डति प्रत्ययः कथं भवति किं प्लस डति इति संख्या किमः संख्यापरिमाणे डति च इति सूत्रम् डति प्रत्यये सति किं भवति डकारस्य इत्संज्ञा भवति केन सूत्रेण चुटु चुटु किम् अवशिष्यते अति अति डित् प्रत्ययः इदानीम् अति इति डित् प्रत्ययः भवति टेः इति सूत्रेण टी इति भागस्य इं भागस्य लोपो भवति क प्लस अति कति इति रूपम् अस्य कति शब्दस्य इदानीं किं भवति बहुगणवतुडति संख्या इति संख्यासंज्ञा भवति कृत्तसुच् इत्यादयः प्राग्वत् भवन्ति अवगतं वा कति कृत्वः कतिधा कतिशः कतिकः इति सर्वम् उदाहरणानि स्पष्टानि वा इदानीं संख्यापदेन किं किं गृह्यते इदानीम् एतत् सूत्रं किं किं करोति संख्यां संज्ञां करोति खलु केषां करोति बहु गण वतु डति इति एतेषां संख्यासंज्ञां करोति लोके संख्या इति पदेन कस्य व्यवहारः भवति एकं द्वे त्रीणि चत्वारि पञ्च षट् इति एतेषामपि संख्या इति पदेन व्यवहारः अस्ति वा बहुगणशब्दानां तावत् संख्यापदेन व्यवहारः प्रचुरः नास्ति परन्तु एकं द्वे त्रीणि चत्वारि इति एतेषां तावत् संख्या इति पदेन व्यवहारः लोके प्रसिद्धः वर्तते खलु तेषामपि अनेन सूत्रेण ग्रहणमस्ति वा तेषामपि संख्यासंज्ञा विधीयते वा इति प्रश्नः आयाति किमर्थम् इति चेत् ये एते कृत्वसुच् इत्यादयः प्रत्ययाः विधीयन्ते ते प्रत्ययाः लौकिकानाम् एकद्वित्रि इति एतेषामपि इष्यते एतेभ्यः अपि कृत्वसुच् इत्यादयः प्रत्ययाः इष्यन्ते उदाहरणार्थं दशकृत्वः शतकृत्वः सहस्रकृत्वः अपरिमितकृत्वः इति वाक्यमेकं वर्तते तत्र कुत्र लघुन्यासे रुद्रप्रश्नलघुन्यासे इदं वाक्यं वर्तते दशकृत्वः शतकृत्वः सहस्रकृत्वो परिमितकृत्वो इति कृत्वा तत्र वाक्यमेकं वर्तते तत्र दशकृत्वः शतकृत्वः सहस्रकृत्वः इति कृत्वसुच् प्रत्ययस्य विधानं दृश्यते इदानीं दशशब्दस्य संख्या इति संज्ञा अस्मात् सूत्रात् विधीयते वा बहु गण वतु डति एषु दशशब्दः आयाति वा बहुशब्दः अस्ति वा अयं नास्ति डति प्रत्ययान्तः नास्ति वतु प्रत्ययान्तोऽपि नास्ति तर्हि दशकृत्वः इति प्रयोगः साधु वा असाधु वा साधुप्रयोगो वा असाधुप्रयोगो वा दशकृत्वः शिष्टः प्रयोगः साधुरेव अयं प्रयोगः साधुप्रयोगः यदि साधुप्रयोगः इति चेत् तर्हि कृत्वसुच् प्रत्ययः कथं विधीयते यतोहि लौकिके लौकिकानां ग्रहणं न भवति खलु
बहुगणवतुडति संख्या अस्मिन् शास्त्रे संख्यापदेन एते एव ग्राह्याः नान्ये इति उच्यते। तर्हि एकद्वित्री इत्यादीनां संख्यासंज्ञा न स्यात्, कृत्वसुच् इत्यादयः प्रत्ययः न भवेयुः एकद्वि इत्यादिभ्यः। अतः संख्यापदेन किं किं गृह्यते? लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति न्यायेन संख्याप्रदेशेषु एतत् सूत्रप्रोक्तानां संख्यासंज्ञावतां ग्रहणे प्राप्ते संख्याया अतिशदन्तायाः कन् इति शदन्तपर्युदासेन लौकिकानाम् एकद्वित्र्यादीनामपि ग्रहणम् अस्ति इति ज्ञायते। इदानीं लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति उक्तम्। एका परिभाषा वर्णिता, पूर्वमपि वर्णिता, बहुवारम् आयाति इयं परिभाषा। लाक्षणिकं किं? संख्या बहुगणवतुडति संख्या इति संख्यासंज्ञा इदानीं लाक्षणिकम्। प्रतिपदोक्तं किं? साक्षादुच्चारितं, लोके तथैव व्यवहृतं प्रतिपदोक्तं। लोके या एकद्वित्रि इत्यादीनां संख्या इति व्यवहारः वर्तते सा प्रतिपदोक्ता वर्तते खलु, साक्षादुच्चारित एवमेव। अनेन न्यायेन संख्याप्रदेशेषु लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति उच्यते। अथवा क्षम्यताम्, ओहो मया अन्यथा उक्तं। प्रतिपदोक्तं किं? बहुगणवतुडति इत्येतेषां संख्या इति संज्ञा प्रतिपदोक्ता। एकद्वित्रि इत्यादीनां संख्या इति संज्ञा तावत् लाक्षणिका। लाक्षणिकं कथं? संख्यायते अनया इति संख्या खलु। एकं द्वे त्रीणि चत्वारि इति एतेषां पदानां संख्या इति संज्ञा, संख्या इति व्यवहारः संख्यायते अनया, गणना क्रियते अनया इति लक्षणेन तत्र एकद्वित्रि इत्यादीनां संख्या इति संज्ञा। बहुगणवतुडति इति एतेषां तावत् प्रतिपदोक्ता संज्ञा। बहुशब्दस्य किं भवति? संख्या इति संज्ञा भवति। गणशब्दस्य संख्या इति संज्ञा भवति। कृत्वसुच् प्रत्ययस्य क्षम्यतां, वतु प्रत्ययस्य संख्या संज्ञा भवति, डति प्रत्ययस्य संख्या संज्ञा भवति इति कृत्वा तत्र प्रतिपदोक्ता संज्ञा बहुगणवतुडति संख्या इति संज्ञा। लाक्षणिका संज्ञा तावत् एकद्वित्रि इत्यादीनां संख्या इति संज्ञा। एवं लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति न्यायेन संख्याप्रदेशेषु कस्य ग्रहणं कर्तव्यं? बहुगणवतुडति इति एतेषामेव ग्रहणं कर्तव्यं। तर्हि एतेषामेव यदि ग्रहणं भवति तर्हि संख्यायाः अतिशदन्तायाः कन् इति सूत्रे ति इति शब्दः वर्तते। कुत्र? डति इत्यत्र अस्ति वा? बहुगणवतुडति, डति इत्यत्र ति इति वर्तते। संख्या शब्द, संख्यावाचकात् शब्द, संख्यासंज्ञकात् प्रातिपदिकात् कन् प्रत्ययो भवति। ति अन्तं वर्जयित्वा षत् अन्तं वर्जयित्वा, षत् पञ्चाशत् त्रिंशत् चत्वारिंशत् इति षत् अन्तं वर्जयित्वा संख्यावाचकेभ्यः कन् प्रत्ययो भवति इति उच्यते सूत्रम्। इदानीं पश्यन्तु, बहुगणवतुडति इत्यत्र षत् अन्तस्य संख्यासंज्ञा विहिता वा? अस्ति वा? नास्ति। नास्ति। तर्हि निषेधः किमर्थं क्रियते? संख्यावाचकात् षदन्तवर्जितात् कन् प्रत्ययः भवति, षत् अन्तः न स्यात्, षदन्तः न स्यात् इति उच्यते। षत् अन्तः संख्यासूत्रे बहुगणवतुडति इत्यस्मिन् सूत्रे षत् इति अन्तस्य संख्यासंज्ञा नैव विहिता एव। यस्य नास्त्येव संज्ञा तस्य पर्युदासः किमर्थम्? तेन किं ज्ञायते? अस्मिन् सूत्रे लौकिकानाम् एकद्वित्रि इत्यादीनामपि संख्या इति संज्ञा वर्तते इति। अवगतं वा? संख्यायाः अतिशदन्तायाः कन् इति सूत्रे प्रदेशेषु, संख्याप्रदेशेषु शदन्तपर्युदासेन षत् अन्तस्य पर्युदासः क्रियते, निषेधः क्रियते। शदन्तं वर्जयित्वा ये संख्यावाचकाः शब्दाः तेभ्यः कन् प्रत्ययो भवति। संख्यावाचकात् प्रातिपदिकात् कन् प्रत्ययो भवति, शदन्तवर्जितात् इति उच्यते। षत् अन्तस्य प्रातिपदिकसंज्ञा एव न, संख्यासंज्ञा एव नास्ति।
षदन्तस्य संख्यासंज्ञायाः एव अभावे किमर्थं तस्य पर्युदासः? पश्यति किं ज्ञायते, किं ज्ञायते? संख्यापदेन लौकिकानामपि संख्याशब्दानां ग्रहणम् अस्ति। प्रदेशेषु संख्या इति पदेन लौकिकानामपि ग्रहणं भवति। तेन एकधा, द्विधा, त्रिधा, पञ्चधा, पञ्चकृत्वः, शतकृत्वः, सप्तकृत्वः, एकैकशः इति संख्यावाचकात् विधीयमानाः प्रत्ययाः एकद्वित्रि इत्येतेभ्यः अपि भवति, इत्येतेभ्यः अपि भवन्ति। अवगतं वा? तेन द्विधा पञ्चकृत्वः। That please explain that Paryudas once again. इदानीं षत् इति अन्तं पदं किमपि अस्ति वा? संख्यावाचकात् संख्यावाचकं पदं षत् अन्तम् अस्ति वा लोके? आम्। 50, 30, 40 इति संख्या इति संज्ञा वर्तते। सा च संज्ञा लौकिकी संज्ञा सा। लोके 50, 30, 40 इत्येतेषां संख्या इति संज्ञा वर्तते। अस्मिन् शास्त्रे 50, 30 इत्येतेषां संख्या इति संज्ञा अस्ति वा? न दृश्यते। बहु गण वतु डति इति एतेषामेव संख्या संज्ञा। बहु शब्दस्य, गण शब्दस्य, वतु प्रत्ययस्य, डति प्रत्ययस्य च संख्या संज्ञा भवति इति अस्मिन् शास्त्रे। लोके 50, 30, 40 इति एतेषां संख्या संज्ञा अस्ति। लोके तेषां संख्या इति शब्देन व्यवहारः अस्ति। परन्तु अस्मिन् शास्त्रे तावत् संख्या इति संज्ञा केवलानां बहु गण वतु डति इति एतेषामेव। इदानीम् अस्मिन् शास्त्रे यत्र यत्र संख्या इति पदम् उपयुज्य कश्चन प्रत्ययः विधीयते तर्हि केषां ग्रहणं कर्तव्यं? बहुगणवति एतेषामेव खलु। येषु षत् इति अन्तः कस्यापि नास्ति। बहुशब्दस्य अन्ते किमस्ति? उकारः वर्तते। षत् इति अन्तः वर्तते वा? नास्ति। बहुषत् इति नास्ति। एवमेव गणशब्दे षत् अन्तः अस्ति वा? गणशब्दस्य अन्तः डति प्रत्ययस्य, वतु प्रत्ययस्य अन्ते षत् इति भवति वा? नास्ति। तर्हि षत् इत्यस्य पर्युदासः किमर्थं क्रियते? किमर्थं? षदन्तं विहाय ये संज्ञकाः भवन्ति तेभ्यः कन् प्रत्ययो भवति इति किमर्थं सूत्रम्? अ इति निषेधः क्रियते। ति षदन्तायाः ति अन्तं न स्यात्, षत् अन्तं न स्यात्। तादृग्भ्यः संख्यावाचकेभ्यः किं भवति? कन् इति प्रत्ययो भवति इति उच्यते। यत् ति अन्तं नास्ति, यच्च षदन्तं नास्ति। नाम जो है उसी का ही निषेध होता है, इसलिए इसको संख्या कहा जाता है। जी, यानी जो है ही नहीं, जिन शब्दों का संख्या ये नाम है ही नहीं शास्त्रोक्त, 50, 30, 40 इत्यादि शब्दों का संख्या ये संज्ञा ही नहीं हो तो उनका निषेध क्यों करें? शदंतों को वर्जित करके, शदंतों को छोड़कर जितने भी संख्यावाचक शब्द हैं उनसे कन प्रत्यय होता है, ये सूत्रार्थ है। तो शदंतों का कहीं संख्या संज्ञा दिया ही नहीं सूत्रकार ने। तो ज्ञापक सूत्र है। हाँ, ये ज्ञापित करता है कि शत का जो निषेध किया है, अशदंताजा, अति शत, जो ति अंत ना हो और जो शदंत ना हो, ऐसा जो सूत्रकार का जो वचन है, जो निषेध पर्युदास जो कर रहा है सूत्रकार, इसे ज्ञापित होता है कि लोक में जो शदंत है, संख्या किस नाम से जाने जाते हैं, हाँ, 50, 30, 40 इत्यादि, तो उन सारे शब्दों का भी संख्या शब्द से ग्रहण होता है। लोक में जो संख्यावाचक शब्द हैं, जो बहुगण वतुडति ये हैं, इन सब का ग्रहण होगा इस सूत्र। संख्या ये जो नाम है, इन दोनों का ही हो। लोक में जो प्रसिद्ध संख्यावाचक है उनका भी ग्रहण होगा, बहुगण वतुडति इनका भी ग्रहण होगा। इससे क्या प्रयोजन हुआ? द्वि इस शब्द का भी, लोक में जो द्वि शब्द को संख्या हम कहते हैं, उससे भी हम धा प्रत्यय कर सकेंगे।
संख्याया विधार्थे धा, संख्यावाचक शब्द से धा ये प्रत्यय होता है। अभी संख्या बहुगणवतुड़ति केवल इतने ही नहीं, अपितु लोक में प्रसिद्ध जो एक द्वि त्रि इत्यादि उनका भी ग्रहण होगा। तो द्वि प्लस धा, द्विधा। पंच, पंचन इस प्रातिपदिक का, संख्या ये संज्ञा नहीं था और ये नहीं थी इस सूत्र से, बहुगणवतुड़ति इस सूत्र के द्वारा पंचन प्रातिपदिक को हम संख्या संज्ञा नहीं देते हैं, परंतु लोक में पंचन शब्द का संख्या ये संज्ञा है इसका। तो लोक में प्रसिद्ध जो पंचन संख्यावाचक पद है, जो शब्द है, उससे भी कृत्वसुच प्रत्यय होगा। एक शब्द का संख्यावाचक संख्या संज्ञा नहीं है, इस सूत्र के द्वारा प्रदान किया हुआ, परंतु लोक में एक शब्द को हम संख्यावाची कहते हैं। तो लौकिकस्यापि एक शब्दस्य संख्यात्वेन परिग्रहः क्रियते, ग्रहणं क्रियते। एवं च शस्प्रत्ययादिषु संख्या इति शब्दम् उच्चार्य यत्र कार्यं भवति तत्र लौकिकानामपि संख्यावाचकानां ग्रहणं भवति इति कथं ज्ञायते? शदन्तस्य पर्युदासात् ज्ञायते। शत इति अन्तस्य पर्युदासः क्रियते खलु, न इति पर्युदास नाम निषेध, निषेध, हाँ, उसको छोड़कर, उसको वर्जित, हाँ, इति पर्युदासेन शदन्तपर्युदासेन किं ज्ञायते? संख्यापदेन लौकिकानाम् एकद्वित्य इत्यादीनामपि ग्रहणम् अस्ति इति ज्ञायते। अवगतं वा? आं महोदय। संख्यापदेन लौकिके एकद्वित्य इत्यादि संख्यापि गृह्यते। इदानीं लघ्वी संज्ञा कुतो न कृता? टी घूभा इतिवत् संख्या इत्यस्यापि किमपि काचित् लघ्वी संज्ञा कर्तुं शक्यते खलु। सम् एतदपि अन्तर्भावं भवतु इति लौकिकसंख्या अपि। अत्र संख्या इति शब्दस्य अन्वर्थसंज्ञाकरणम् अपेक्षितं वर्तते सूत्रकारस्य। सूत्रकारः किम् अभिप्रैति इति चेत् अत्र संख्या इति चेत् केवलं संख्या इति किमपि नाम नास्ति, तत् अत्र तु अर्थः अपि अपेक्षते। संख्यायते, सम्यक् ख्यायते अनया, संख्यायते अनया इति संख्या इति। तेन किं साधितम् इति चेत् बहुशब्दः इदानीं विपुलार्थोऽपि वर्तते, विपुलार्थकः अपि वर्तते, बहुगण एकद्वित्रि बहु इत्यस्मिन् अर्थेऽपि बहुशब्दः वर्तते। संख्यायते अनया इति संख्या इति करणेन बहुशब्दः यः विपुलार्थकः वर्तते तस्य ग्रहणं न भवति, केवलस्य एकद्वित्रि इत्यादि इत्यादि विवच्छेदेन संख्याविशेषम् आह, संख्याविशेषं बहुशब्दः आह, तस्य ग्रहणं भवति। अन्वर्थसंज्ञाविज्ञानात् यो वैपुल्ये बहुशब्दः, उदाहरणार्थं बहुरोदनः इति, यश्च संघे गणशब्दः महान् भिक्षूणां गणः इति, न तयोः अत्र ग्रहणं। किमर्थं? न हि ताभ्यां संख्यायते, गणना किमपि न क्रियते तत्र। बहुरोदनः इत्यत्र बहुशब्दे बहुशब्दः विपुलार्थं वदति, न तु गणना काचित् क्रियते तत्र। महान् भिक्षूणां गणः इत्यत्र गणशब्दः कस्य अर्थस्य वाचकः इति चेत् संघार्थस्य वाचकः। अत्र बहुरोदनः इत्यत्र बहुशब्दः, भिक्षुणाङ्गणः इत्यत्र गणशब्दः, यद्यपि बहुगणशब्दो वर्तेते, परन्तु संख्या संख्यायते अनया इति संख्या अन्वर्थसंज्ञाविज्ञानात् वैपुल्यार्थकस्य संघार्थकस्य बहुशब्दस्य गणशब्दस्य संख्यासंज्ञा न भवति। अवगतं वा? यो बहुगणौ एकद्वि संख्या व्यवच्छेदेन संख्याविशेषमाहतुः तयोरेव ग्रहणम्। बहुशब्दः यथा एकं द्वे त्रीणि अथवा एकवचनं द्विवचनं बहुवचनं, बहुवचनम् इत्यस्य कः अर्थः? त्र्यधिकम् इत्यर्थः खलु, त्रि अथवा द्व्यधिकम् इत्यर्थः बहुशब्दस्य। एवं गणशब्दस्य गणना इत्यस्मिन् अर्थे यदा गणशब्दः प्रयुज्यते कौण्ट् इत्यस्मिन् अर्थे तदा संख्या इति संज्ञा भवति। अतः लघ्वी संज्ञा न कृता, टी घूभ इतिवत् संख्यायते अनया इति।
अवगतं वा? आम् आम्। अतः वृत्तिमध्ये नाम वैपुल्यार्थक यदा अस्ति तदा तस्य संख्या संज्ञा नास्ति इति वा? सत्यं सत्यं। वैपुल्यार्थः यदा विपुलता इति अर्थः बहुशब्दस्य तदा बहुशब्दस्य संख्यासंज्ञा नास्ति। बहुरोदनः इत्यादिषु तत् संख्यासंज्ञा नास्ति। भिक्षूणां गणः इत्यत्र तत्र गणशब्दस्य संख्यासंज्ञा नास्ति। इदानीं यदि कुत्र अस्ति महोदय? कुत्र अस्ति संख्यासंज्ञा? बहु इत्युक्ते वैपुल्यमेव खलु। न, बहुवचनम् इत्यत्र कः अर्थः विपरीतः? बहुषु बहुवचनं। बहुषु बहुवचनं। बहुवचनं तत्र बहुवचनम् इति शब्दस्य तत्र बहु इति शब्दस्य कः अर्थः इति चेत् द्व्यधिकम् इत्यर्थः खलु। एवं गणशब्दस्य गणना इत्यस्मिन् अर्थे कौण्ट् इत्यस्मिन् अर्थे संख्यावाचकत्वं। संघः इत्यस्मिन् अर्थे गणशब्दस्य संख्या इति संज्ञा नास्ति। इदानीं यदि अन्वर्थसंज्ञा इति विज्ञायते संख्यायते अनया इति संख्या, तर्हि किमर्थमिदं सूत्रं बहुगणवतुडति इति एतेषां किमर्थं बहुगणशब्दानां ग्रहणं किमर्थं करोति भवान् इति पृच्छति सूत्रकारस्य। संख्यायते अनया इति संख्या, तर्हि एकद्वित्रि इत्यादीनामपि ग्रहणं भवति वा? एकद्वित्रिशब्दैरपि संख्यायते खलु। एकं द्वे त्रीणि चत्वारि इति एतैरपि शब्दैः संख्यायते खलु। अतः तेषामपि संख्या इति संज्ञा अस्ति। एवमेव बहुशब्दः यदा संख्यार्थकः एवं गणशब्दः यदा संख्यार्थकः तदापि संख्यायते अनया इति अन्वर्थसंज्ञा विज्ञानादेव बहुगणशब्दयोरपि संख्यासंज्ञा सिद्ध्यति खलु। संख्यासंज्ञा सिद्ध्यति। किमर्थं तयोः यः ग्रहणं मास्तु। संख्यायते अनया संख्या वतुडति संख्या इति उच्यताम्। वतुडति संख्या इति उच्यताम्। तदा वतुशब्दस्य डति प्रत्ययस्य च संख्यासंज्ञा भवति इति विज्ञायते। संख्या इति अन्वर्थसंज्ञा विज्ञानात् एकद्वित्रि इत्यादीनां ग्रहणम् अपि भवति। बहुशब्दस्य गणशब्दस्य संख्यावाचकस्य ग्रहणं स्वयं सिद्ध्यति खलु। किमर्थं बहुगणशब्दयोः ग्रहणं करोति सूत्रकारः इति चेत् एतादृशाः संख्यावाचकाः अन्येपि सन्ति। भूरि इति शब्दः। भूरि शब्दं श्रुतं वा? भूरि इति पदं श्रुतं वा लोके? आम्, अतीव इति अर्थे। अतीव इति अर्थे, अधिकम् इत्यस्मिन् एव अर्थे। तत्रापि संख्या काचित् वर्तते तत्र। एतेषां भूरि इत्यादीनां ग्रहणं प्रभूतम् इत्यस्यापि अधिकमित्येव अर्थः। एकद्वित्रि बहु इत्यस्मिन्नेव अर्थे प्रचुरं भूरि इत्यादीनां शब्दानामपि ग्रहणं वर्तते। इत्यस्मिन् अर्थे तेषां प्रयोगः वर्तते। यदि अत्र बहुगणशब्दयोः पाठः न स्यात्, केवलं संख्यायते अनया इति संख्या इति अन्वर्थसंज्ञा विज्ञायते, तर्हि बहुगणशब्दयोः ग्रहणं भवति। अनयोः सह आभ्यां सह किं भवति? भूर्यादीनां शब्दानामपि ग्रहणं स्यात्। अतिव्याप्तिदोष। तद्वारणार्थं भूर्यादीनां निवृत्त्यर्थं संख्यासंज्ञा विधीयते बहुगणशब्दयोरपि। अवगतं वा? बहुगणशब्दयोः वैपुल्ये संघे च वर्तमानयोः यः ग्रहणं नास्ति। कुतः? संख्यावाचिनोरेव। संख्या इति अन्वर्थसंज्ञा विज्ञानात्। तर्हि किमर्थम् इदं बहुगणशब्दयोरपि पाठः मास्तु? संख्यायते अनया इति संख्या इति अन्वर्थसंज्ञा विज्ञानात् बहुगणशब्दयोः संख्यावाचिनो ग्रहणं स्वयं सिद्ध्यति एकद्वित्रि इत्यादीनाम् इव इति चेत् तेषां ग्रहणं सिद्ध्यति। भूर्यादीनामपि ग्रहणं प्राप्नोति। भूरि प्रचुर इत्यादीनामपि ग्रहणं प्राप्नोति। तेषां वारणार्थं
भूर्यादीनां वारणार्थं बहुगणशब्दस्य पाठः क्रियते। अवगतं वा? बहुगुणशब्दयोः वैपुल्ये सङ्घे च वर्तमानयोः यग्रहणं नास्ति, संख्यावाचिनोरेव भूर्यादीनां निवृत्त्यर्थं संख्यासंज्ञा विधीयते। अत्र समापयामः वा? एकं वार्तिकमेकम् अवशिष्यते। वार्तिकमेकम् अवशिष्यते, तत् कुर्मः। श्वः अवकाशः वर्तते वा? कति वादने महोदय? वर्तते महोदय। त्रिवादने अथवा अन्यस्मिन् समये रात्रौ वर्तते वा अवकाशः? वर्तते। रात्रौ सर्वेषां वर्तते वा? आं महोदय। कदा भवन्तः सूचयन्तु।